श्रीनवनागनामस्तोत्रम् अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्ति स्तोत्रम् आरक्तेन शरीरेण रक्तान्तायत लोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे सुस्वेतेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्भबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामित तेजसा संगशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात् श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। श्रीनागराजकवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः
ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फलामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्ति स्तोत्रम् आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतु घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु
नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमि संस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात् श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फलामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कंठं संकर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्ति स्तोत्रम् आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमासु करोतु मे सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमासु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतु घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन
चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासु ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामित तेजसा संगशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फलामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्तिस्तोत्रम् आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः
महापाप विषं हत्वा शान्तिमाशु करोतु मे सुस्वेतेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फलामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कंठं संकर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः
महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्ति स्तोत्रम् आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति
सर्वविघ्नविवर्जिताः। श्रीनागराजकवचम्। नागराजस्य देवस्य कवचं सर्वकामदं। ऋषिरस्य महादेवो गायत्री छन्द ईरितः। ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः। देवता नागराजस्तु फलामणिविराजितः। सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा। कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं। वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः। उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं। मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु। वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः। तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं। शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातः काले विशेषतः। तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्तिस्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः। महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः। अनन्तो नागराजेन्द्रः शिवपादार्चने रतः। महापापविषं हत्वा शान्तिमाशु करोतु मे। सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः। चारुभोगकृताटोपो हारचारुविभूषणः। वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान्। महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा। तेजसा चातिदीप्तेन कृतः स्वस्ति कलाञ्छनः। नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः। करोतु मे महाशान्तिं सर्वदोषविषावः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः। कण्ठे रेखात्रयोपेतो घोरद्रष्टायुधोद्यतः। कर्कोटको महानागो विषदर्पबलान्वितः। विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपद्मायते क्षणः। पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः। ख्यातः पद्मो महानागो हरपादार्चने रतः। करोतु मे महाशान्तिं महापापं विषक्षयम्। पुण्डरीकनिभेनापि देहेनामिततेजसा। सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा। महापद्मो महानागो नित्यं पशुपतौ रतः। विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे। सामेन देहभारेण श्रीमत्कमललोचनः। विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया। शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः। महाविषं महापापं
हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। श्रीनागराजकवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कंठं संकर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्तिस्तोत्रम् आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमासु करोतु मे सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमासु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्ति कलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतु
घोरद्रष्टायुधोद्यतः करकूटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यति नित्यं तथा पापपरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कंठं संकर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अनन्तं वासुकीं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातः काले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्रीनागशान्तिस्तोत्रम् आरक्तेन
शरीरेण रक्तान्तायत लोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे सुस्मितेन तु देहेन सुस्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकीर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराटतक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरद्रष्टायुधोद्यतः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा सङ्गशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिधूर्तविषं घोरं शान्तिमाशु करोतु मे सामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा स्वर्गसंस्थिता गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिता पाताले ये स्थिता नागा सर्वेऽप्यन्ये समाहिता रुद्रपादार्चने शान्ता कुर्वन्तु मम शान्तिकम् नागन्यो नागपत्न्यश्च तथा कन्याः कुमारिका शिवभक्ता सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तिनाच्छ्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तिदं सिद्ध्यति नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फलामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कंठं संकर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं
मर्माङ्गमश्वसेनस्तु पादावस्वतरुवतु वासुकिः पातु मे प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः।